സഹസ്രശീർഷം ദം വിശ്വാക്ഷം വിശ്വശംഭും വിം നാരായണം ദമക്ഷരം പരമം പദം പരമാ നിത്യം വിശ്വം നാരായണ ഗുഹരി വിശ്വമേ വേദം പുരുഷത്തത് വിശ്വമുപജീവത്തെ पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महात्मेयम् विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यत् च किञ्चिजगत् सर्वं दृश्यते श्रूयते पिबाम् अन्तर्बहिश्च तत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययगभिगुं समुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रदीकाशगुं हृदयं जाभ्यधोमुखम् अधो निष्ट्या विदस्त्यानाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्तदगुं शिलाभिस्तुलं भत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानाग्निर्विश्वार्चिर्विश्वतोमुखः सोग्रभुग् विभजन् तिष्ठन्नाकारमचरः कविः तीर्य ऊर्ध्वमधशायी रश्मयस्तस्य सन्तदाम् तन्दापयति स्वं देहमापादलमस्तगः तस्य मध्ये वन्निशिखा अणीयो ओर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था द्युल्लेखे बभास्वरां नीवारशोकवत्तन्वीपीता तस्यायाम परमात्मा व्यवस्थितः स ब्रह्म सशिवः स हरि सेन्द्रसोऽक्षरः परमस्वराड् ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुगम्भीर्याणि प्रवोचयः पार्थिवानि विममेरजागुं श्रियोस्कभायदुत्तरगुं सतस्तं विचक्रमाणस्त्रे दोरुगायो विष्णोरराडमसि विष्णो पृष्ठम शिविष्णो स्नप्रे ए स्थो विष्णो स्यूरसि विष्णो ओर्ध्रुवमसि वैष्णवम शिविष्णवे त्वा ॐ शन्तिः